ओम श्री गुरुभ्यो नमः। हरि ओम नेत्राय नमः। ओम शिवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, दिङ्गृष्टाय नमः, वासुदेवाय नमः, प्रजन्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, दुःखिताय नमः, नरसिंहाय नमः, च्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्ण परब्रह्मणे नमः, उत्तिष्ठन्तपदपिशाचाः ये देवं बालकाः ये तेषां ब्रह्मकर्मसमारभे एतवं भोः ॐ भोः ॐ स्वाहा ॐ महा ॐ जनाः ॐ तपः ॐ सत्यं मोदक्षरवे अन्यं भगवते सुधीमहि धियो जनः प्रचोदयातमपोज्यतिरसमृतं ब्रह्मपूर्वस्रं श्रीभगवदाग्नेया भगवत्रीत्यर्थं सवेशोभने द्वितीयमुहूर्ते श्रीमहाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयप्रार्थे श्वेतवराहकल्पे यवस्मतुन्नन्तरे कलियुगे वर्तमानवादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे वर्तमानं व्यावहारिक चांद्रमानेन श्री प्लवनादंवत्सरे शुभवक्षितुदे शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं विजयनिष्ठाय मत्स्यान्वित श्रीमानस्य गोत्रस्य नाम्नस्य गौतमस्य गोत्रस्य भोगे भजङ्गमन्त्रामाचरणं च लक्ष्मी नरसम्मानान्यस्य गोपालाचरणं च सत्यवतीनान्यस्य यामिनीनान्यस्य धामिनीनान्यस्य सहकुटुम्बानां गौतमस्य गोत्रस्य कृष्णमाचरणं च सूर्यमणिनान्यस्य ऐश्वर्यानं साई हेमन्तान्यस्य सहकुटुम्बानां ब्रह्मस्य गोत्रस्य अमरतीर्थनान्यस्य कल्याणनान्यस्य अक्षतलक्ष्मीनां च ऋतिकानां सहकुटुम्बनां गोत्र सिद्धार्थ अशोक चरणन्यस्य लक्ष्मीबाई संतोषकुमारनं च नवज्योतिनं च कार्तिकेयनन्यस्य भानुप्रियानन्यस्य स्वातिनान्यस्य सहकुटुम्बानां उपनीलगोत्रस्य अशोकनान्यस्य रूपालीनान्यस्य कौशिकनान्यस्य तोरलनान्यस्य सहकुटुम्बानां सुवर्णगोत्रस्य धन्यमूर्तनान्यस्य वैशल्यनान्यस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारेड्डं श्रीदेवनं सायमानसनान्यस्य साई मनोजरानं सहकुटुम्बानां शिरसालगोत्रस्य नारायणनान्यस्य अन्नपूर्णनान्यस्य शाङ्कसेनान्यस्य कृष्णसायनान्यस्य सहकुटुम्बानां सावकुलगोत्रस्य कृष्णरेड्डन्यस्य सोमानन्दस्य साई प्रीतं रेड्डिनान्यस्य सहकुटुम्बानां इरिगनोलगोत्रस्य शरच्चन्द्रेड्डन सुप्रिया भगवान् शोभानं सहकुटुम्बानां अर्जुनोलगोत्रस्य हर्षवर्धनेड्डनस्य मनीषानान्यस्य नरसिंहारेड्डं च इन्दुमतीनान्यस्य सहकुटुम्बानां सांख्यनगोत्रस्य श्रीशैलनान्यस्य विजयलक्ष्मीनान्यस्य श्रीकान्तनान्यस्य अनुषानान्यस्य वर्णिकानान्यस्य श्रीनाथनान्यस्य श्रवन्तीनान्यस्य सहस्रान्यस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहस्य सोनीनान्यस्य विकासनान्यस्य अभिषेकनां सहकुटुम्बानां अभिषेकनां सहकुटुम्बानां सांख्यासगोत्रस्य श्रीशैलनान्यस्य विजयलक्ष्मीनान्यस्य श्रीकान्तनान्यस्य अनुषानान्यस्य वर्णिकानान्यस्य श्रीनाथनान्यस्य श्रवन्तीनां सहस्रनां सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनान्यस्य सोनीनान्यस्य विकासनान्यस्य अभिषेकनां सहकुटुम्बानां तिरुकनोलगोत्रस्य महिपालरेड्डिनान्यस्य मञ्जुलानान्यस्य यशवन्तरेड्डिनान्यस्य कवितानान्यस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचारिणान्यस्य सुजातानां कृष्णनान्यस्य बालाजी वेङ्कटनान्यस्य सहकुटुम्बानां हामेर्लगोत्रस्य वेङ्कटरमणानान्यस्य लक्ष्मीनान्यस्य सहकुटुम्बानां अपोनसगोत्रस्य वंशकृष्णान्यस्य हेमदानं सहकुटुम्बानां वैद्युतमहर्षिगोत्रस्य विजयकुमारनान्यस्य कल्याणनान्यस्य विष्णुवर्णिकानंद युवन सूर्यानं सहकुटुम्बानां विपरीतगोत्रस्य विकासनान्यस्य पावनान्यस्य लक्ष्मीचरणं वैभवानं सहकुटुम्बानां निकुलपालगोत्रस्य मल्लेशनान्यस्य नागवरनान्यस्य परमेश्वरनान्यस्य साहित्यानान्यस्य माधवनान्यस्य सहकुटुम्बानां विपल्लगोत्रस्य नागवेङ्कटसन्दीपनान्यस्य मोनिकानान्यस्य ज्ञानेन्द्रनान्यस्य वेङ्कटराणान्यस्य श्यामलानान्यस्य सहकुटुम्बानां वैडुबालगोत्रस्य बाबूराणान्यस्य शिवकुमारेणान्यस्य कृष्णकिरणान्यस्य विनय कार्तिनान्यस्य दीप्तिमारेणान्यस्य क्रियानान्यस्य रोहितानन्द सहकुटुम्बानां वज्रनेलगोत्रस्य सत्यनारायणान्यस्य चन्द्रकलानान्यस्य नवीनकुमारनान्यस्य नीलनान्यस्य सहस्रान्यस्य लक्ष्मीनां सहकुटुम्बानां यरकुलगोत्रस्य मोहन रेड्डिनान्यस्य वाणीनान्यस्य ऋषिकेश रेड्डिनां सहकुटुम्बानां चिरकुलगोत्रस्य वेणुगोपाल रेड्डिनान्यस्य उमादेवीनान्यस्य हर्षवर्धन रेड्डिनान्यस्य हरिवर्धन रेड्डिनान्यस्य सहकुटुम्बानां बसवनेलगोत्रस्य शिवप्रसादनान्यस्य
पशुपतिगोत्रस्य यादवकुलगोत्रस्य मोहन रेड्डिनन्यस्य वाणीनन्यस्य ऋषिकेश रेड्डिनन्यस्य सहकुटुम्बं चिरकुलगोत्रस्य वेणुगोपाल रेड्डिनन्यस्य उमादेवीनन्यस्य हर्षवर्धन रेड्डिनन्यस्य हरिवर्धन रेड्डिनन्यस्य सहकुटुम्बानां पशुपतिगोत्रस्य शिवप्रसादनन्यस्य स्वातिनन्यस्य सौर्यतेन सुब्बानन्यस्य वेङ्कटरमणस्य सहकुटुम्बानां भारद्वाजगोत्रस्य फलितानस्य सेजनस्य वेङ्कट श्रीकान्तस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य नरेन्द्रगौडनन्यस्य अनीतानस्य शशिधरगौडस्य सतीशगौडस्य सुचरितानस्य आदित्यनस्य कृतिकानस्य विजयकुमारस्य अवन्तिकानस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य श्रीधरगौडनन्यस्य राधिकानस्य सौम्यानस्य विजयसाईगौडस्य राव्यानस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य कौंडिन्यगोत्रस्य नागभूषणगौडनस्य स्वरूपरेणन्यस्य साहित्यगौडनस्य संगीतानस्य सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्यस्य अरुणनन्यस्य फलविरणं सहकुटुम्बानां रामादिगोत्रस्य सन्दीपनन्यस्य श्रावणेन श्रेयान्दायनं सहकुटुम्बानां बसवनब्रह्मशिवगोत्रस्य नागराजनन्यस्य श्रीलतनस्य शिवकुमारनन्यस्य आकांक्षानं सहकुटुम्बानां मिथुनगोत्रस्य ईश्वररावणस्य सत्यवदनस्य रोहिणीनन्यस्य अमृतानन्यस्य गुरुचरणनन्यस्य मिहिरानन्यस्य किशोरनन्यस्य श्रीलतनस्य निखिलनन्यस्य निकितानन्दिगमनजस्रणं सहकुटुम्बानां आत्रेयगोत्रस्य सूर्यनारायणमूर्तिनन्यस्य कर्णश्रीणं सहकुटुम्बानां कौंडिन्यगोत्रस्य कनकराजनस्य सीतानस्य ऋतुघ्नस्य साईरक्षितानं सहकुटुम्बानां दक्षिणमहामलगोत्रस्य शङ्कररामस्य लक्ष्मीदेवीनाम्यस्य मनोहररामस्य भानुतेजनाम्यस्य मीरानाम्यस्य गौतमनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतरावणस्य सुवर्णनस्य संहितानं धैर्यदानं सहकुटुम्बानां भारतगोत्रस्य साम्बशिवदीपकं शैलेन श्रीधराव्यं श्रीधनं प्रभादेनं सहकुटुम्बानां प्रतिष्ठमहर्षिगोत्रस्य साई दिनेशान्यस्य श्रावणीनान्यस्य श्रीहन्नं सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनरावनन्यस्य रेणुकानन्यस्य साई लक्ष्मीनन्यस्य प्रीतिनं सहकुटुम्बानां चलकुलगोत्रस्य सन्तोषकुमारनन्यस्य रजितानन्यस्य वेङ्कटम्मानन्यस्य सहकुटुम्बानां गौतमसूत्रस्य पट्टाभि रामाशरणनन्यस्य माधवीनं सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनन्यस्य राम अनिलानन्यस्य सहकुटुम्बानां आत्रेयगोत्रस्य एयं वंशनन्यस्य लक्ष्मीदिव्यानं सहकुटुम्बानां निलवरगोत्रस्य रवीन्द्रनाथरेड्डं सुभाष निहारकरेड्डं कार्तिकारेड्डं च रामसुब्बारेड्डं च नागरक्षणं सहकुटुम्बानां कश्यपऋषिगोत्रस्य अनुजनन्यस्य अभिषानं सहकुटुम्बानां कश्यपऋषिगोत्रस्य प्रवीणकुमारनन्यस्य अमानन्यस्य ऋत्विकनन्यस्य मानसनं सहकुटुम्बानां मुत्यम्मेटिगोत्रस्य सरोजिनीबाईनन्यस्य भाग्यनन्यस्य श्रीनिवासनन्यस्य कवितानन्यस्य सिद्धार्थनन्यस्य सहस्रणं सहकुटुम्बानां सौम्यगोत्रस्य इन्दिराबाईनन्यस्य मोहन शिवकुमारनस्य श्रुतिनन्यस्य अभिषेकनं सहकुटुम्बानां पुरीगोत्रस्य राजेन्द्रनन्यस्य निर्मलानन्यस्य नितीशनस्य प्रणेशं सहकुटुम्बानां कुरसालगोत्रस्य अभिषेकनन्यस्य रेणुकानन्यस्य अभिश्रीनन्यस्य रेयनस्य सहकुटुम्बानां भारद्वाजगोत्रस्य ऋतुषनन्यस्य अमानन्यस्य विनायकनं सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारनन्यस्य शारदानन्यस्य हरीशनन्यस्य विक्टोरियानन्यस्य दियानन्यस्य स्निग्धानं सहकुटुम्बानां पाण्डुरगोत्रस्य बालकृष्णनन्यस्य मञ्जुलानन्यस्य वीरदानन्यस्य तेजस्विनन्यस्य महेशनन्यस्य देवांशं सहकुटुम्बानां गोगर्लगोत्रस्य देवानन्दनन्यस्य वरदश्विनन्यस्य वाणिसनिम्नन्यस्य नागराजनं सहकुटुम्बानां पुरमालगोत्रस्य रोशनन्यस्य इन्दुनन्यस्य अक्षितानन्यस्य निष्ठानं सहकुटुम्बानां कन्नुगुलगोत्रस्य साईकिरणन्यस्य प्रतिभानन्यस्य षण्मुखानन्दं सहकुटुम्बानां भारतगोत्रस्य रतन बालचन्द्रनन्यस्य शाश्वतं कार्तिकरत्नं सहकुटुम्बानां यमदैत्यगोत्रस्य शङ्कररावणस्य शोभन शिवकुमारनस्य राधिकानन्दस्य गायत्रीनं महेशनं त्रेयानं सहकुटुम्बानां कौण्डिन्यगोत्रस्य चंद्रपालगोत्रस्य हरिप्रसाद रेड्डिनं ज्योतिनं सत्येन्द्रप्रसाद रेड्डिनं सैन्यप्रसाद रेड्डिनं धर्मं प्रतिमं गोत्रस्य जयकुमारस्य प्रसादेन राजानं सार्यानं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगोनन्यस्य काव्यानन्यस्य प्रणवीनन्यस्य यशस्वनं सहकुटुम्बानां मराठगोत्रस्य हनुमन्तरावणस्य लक्ष्मणस्य पार्थानन्यस्य
स्वातेनान्विष रुक्मिणान्विष आदित्यनन्दागमनं मुदुरपालगोत्र सुधाकर रेड्डिनं सरोजनान्विष वंशीरिष्टनान्विष हरिदिव्यान् स्वराभिवीनं मयूखानन्दागमनं टंगुटोरी गोत्रस्य वरुण कुमारेण सुष्मन् तन्विहानं मदन मोहन रेड्डिनं भूलक्ष्मी देवनं दागमनं गोत्र मोहनन्विष राजेश्वरन्विष हर्षवर्धन गौंडन सहकुटुंबनं गौंडन गोत्र सनातन गोत्र सिद्धार्थन साई प्रियदर्शन शोभानंद सहकुटुंब मुद्रण गोत्र रामगोपालितन्विष श्रावणान्विष गोवर्धन विजयलक्ष्मण सहकुटुंबनं मार्कंड गोत्रस्य वेणुगोपालन्विष वाणेश्वरन्विष विनीतन्विष पृथ्वीशरण सहकुटुंबनं कोमनोल गोत्रस्य अक्षत रेड्डंश वर्धनान्विष राजेश रेड्डंश नम्रतानं सहकुटुंबनं तिरुपाल गोत्रस्य रविशंकरन्विष रजनीन्विष उमा महेश्वरन्विष विजयलक्ष्मण सहकुटुंबनं गोत्रस्य रविशंकरन्विष रजनीन्विष उमा महेश्वरन्विष विजयलक्ष्मण सहकुटुंबनं वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रन्विष निर्मलानन्विष अभिजितं सहकुटुंबनं भारद्वाज गोत्रस्य मधुनारायणं निखिलानं सहकुटुंबनं काश्यपगोत्रस्य रमादेवीनन्विष अमाद्यनन्विष सूर्यरामं सहकुटुंबं कौंडिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लवनशर्मनन्विष मीनाक्षी देवीनन्विष तेजस्वनं सहकुटुंबनं टंगुटूरुगोत्रस्य दुर्गशेटं स्वशेषं हंसने रेड्डंश प्रचेत रेड्डं सहकुटुंबं कौंडिन्यगोत्रस्य वसुंधनं गायुधं दीपांशुवनं दक्षिणं सावित्रनं सहकुटुंबं मुरुगोलगोत्रस्य वीरप्रवीणं तेजनन्विष आरुषं निर्वाणं सहकुटुंबं शिवगोत्रस्य चंद्रकुमारं स्टेलानं सूर्यकुमारं कार्तिकेयनं सहकुटुंबनं नागेंद्र महाजगोत्रस्य रणजित कुमारन्विष मणिजनन्विष रेणुकानन्विष धीरनन्विष प्रभुनन्विष गौतम कुमारं सहकुटुंबनं गौतमगोत्रस्य फणिकुमारं सौजन्यनन्विष वेंकट नागरिकस्य सहकुटुंबं सूर्यकुलगोत्रस्य राजेंद्रनं सुरेखन शिवरामन कृष्णस्य बालाजितनं कलावतनं सहकुटुंबं सिद्धनन्द गोत्रस्य वीर वेंकट सत्यनारायण ब्रह्मनन्विष वाणिनन्विष सृजन परमहंस लक्ष्मी सतीनन्विष यानं सहकुटुंबानं वसिष्ठगोत्रस्य वेंकट सौभानं सल्पनं दियानं सज्जनं सहकुटुंबं मुडाळ गोत्रस्य महेशनन्विष आकडे मुडाळ गोत्रस्य महेशन शारदं सुमनस्य मीनाक्षिनं सहकुटुंबं तिरुमंदल गोत्रस्य वेंकट विष्णुमूर्तिनन्विष वीर वाणिनन्विष दाक्षिण हिमवेन्द्रनं सहकुटुंबानं श्रीवत्सगोत्रस्य जगन्मोहन रावणन्विष भावनन्विष साईमानस्य भारतनं सहकुटुंबं राजनाथ गोत्रस्य श्री कल्याण सुधारन श्री वैष्णव सहकुटुंबं नेनूर गोत्रस्य अश्विन रेड्डिनन्विष अश्विन रेड्डिनन्विष पावनिनन्विष टीना रेड्डिनन्विष रेयन रेड्डनं सहकुटुंबं पीतर गोत्रस्य राकेशनं सहकुटुंबानं इतर गोत्रस्य राकेशनं सहकुटुंबानं कोणल गोत्रस्य दुर्गाप्रसन्नं सुब्बलक्ष्मणन्विष यशवंत वेंकट साईकुमार शामिक गौरकिरणं सहकुटुंबानं सुवर्णस्य गोत्रस्य अग्निमित्रं श्रुतिनन्विष अरुष्णन्विष ज्ञानेश्वरन्विष रत्नमारनन्विष सहकुटुंबानं परिगिगोत्रस्य अरुणकुमारस्य भवितं गुणाद्यं गुणवर्धनं सहकुटुंबानं परिगिगोत्रस्य अनिलकुमार सत्यस्वप्नं सुदीक्षं सुवंशिकं इन्द्रकरणं सहकुटुंबानं चरकुलगोत्रस्य मोहन रेड्डिनं सुसिद्धानंद श्री लवनीतं श्री लक्ष्मण राजा रेड्डिनं सहकुटुंबं कौंडल गोत्रस्य रंगैगुणन्विष मंगमनस्य साईराम गोत्रस्य सहकुटुंबं सिंचल गोत्रस्य वेंकट गोत्रस्य कांचनस्य मधुरिमानस्य महालक्ष्मी साईराम श्रीनिवास सत्यवतं सहकुटुंबानं काप्रवेण गोत्रस्य राजेरन्विष अंजम्मानंद कृष्णानन्विष गंगामन श्रीगन्नन्विष मुरळीन ज्योत्रानंद सहकुटुंबानं प्रतिगाम गोत्रस्य राधाकृष्णानन्विष ममतानंद दीपकनन्विष वैशिल्यनन्विष वेंकटरमण श्रीरानंद सहकुटुंबं धनकुल गोत्रस्य राधामूर्तिनन्विष सुशीलन दिनेश कुमारं पावनिनन्विष आयरानंद सहकुटुंबं बुधनकुल गोत्रस्य रजित कुमारनन्विष प्रियंकानन्विष अव्यानन्विष आर्यनंद सहकुटुंबं हिंदी गोत्रस्य रामसोमेश्वर रावणं सुजातनं सहकुटुंबं बुधनकुल ब्रह्मणेश्वरस्य शिवकुमारनन्विष भवानीनन्विष विवेकमन श्रुतिनं सहकुटुंबानं पुरमनोल गोत्रस्य कोटेश्वर रावणन्विष शेषकुमारनन्विष वेंकटसाईनन्विष हर्षितानन्विष सहकुटुंबानं शिवगोत्रस्य साईकिरणन्विष हेमलतानन्विष पद्मानन्विष शैलजानंद सहकुटुंबानं पशुबली गोत्रस्य श्रीकांतनन्विष अमृतानन्विष श्रेयानन्विष मुकुंदनन्विष अनुराधानंद सहकुटुंबानं कौंडिन्य गोत्रस्य श्रीनिवासराजनन्विष कृष्णकुमारनन्विष हृषिकेशं श्रीरामचंद्रन सहकुटुंबानं वेदर गोत्रस्य चंद्रशेखर रेड्डंस माधुरीनन्विष साईकृष्ण वंशीकृष्ण रेड्डंस वज्रम्मानं सहकुटुंबानं पाळसेकर गोत्रस्य पुल्लय्यनन्विष हेमनाथनन्विष सिद्धार्थ साईचंद्रनन्विष भार्गवीनन्विष चारु हासनं सूर्यतेजनं सहकुटुंबानं कौंडिन्य गोत्रस्य श्रीधर गौंडन्विष रजितनन्विष हर्षवर्धनन्विष परिणयनं सहकुटुंबानं जलसट्टगोत्रस्य प्रभाकर रेड्डंस सुदीप्नन्विष पद्मावतनन्विष वसन्तीनन्विष बालमहेश्वरनं सहकुटुंबानं
केङ्गलपत्रस्य नरेष्टान्विषा नागराविनन्विषा मनीश्वरस्य सत्यमंस मनोजंस मनमनं सागरं पालगिरत सोमयनं स्वरूपाजिनं हिरण्यनं स नितेशांत निमेशांत अकुडमनं पुण्यं लोकस्य पतंगं स मनन्यस्य सुमित्रानंदिस्य लक्ष्मीपतिं गीतानांस वेदानांस आराध्यनं सागरं पुलिबलवत्रस्य दొడ్ల వెంకటేశ్వరులం వెంకటరత్నంత రమేష్టం సహకుటుంబానం సనాతనవత్రస్య శ్రీనివాసాన్యస్య పూర్ణిమానంస రాహులంస రమ్యశ్రణం సహకుటుంబనం బయలుపర్వత్రస్య అమరేంద్రరెడ్డినందిస్య లింగారెడ్డినందిస్య వసుమతినంస విజయ భాస్కరెడ్డినందిస్య హరిప్రియానం తన్వీరెడ్డంస మన్వీరెడ్డం సహకుటుంబం లేవగోత్రస్య కుమారుడంస ప్రశాంతినందిస్య యజుర్వేద్ కుమారస్య వెంకట రమణ ఆనందమనం సహకుటుంబం సతీష్ణసూరిగోత్రస్య నాగభూషణనందిస్య ललितानंदिस वीरेंद्रांस सुमनशीणंस आशुतांस अनीशनंदिस अजयंस अय्यंस आहकुडमनं बलिशेट्टिवत्तस्य वेंकटेश्वरनंदिस लक्ष्मीनंदिस वेंकट साई चैतन्यनं सहकुटुंबानं श्री भगवदाग्नेय भगवद्गीतरं प्रायसंजंस देवी पशुदेवता पूजा अंतकर्षि ओम ध्यानं सर्वमंगलमांगल्ये श्री सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणं चन्द्रमात्रं ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं मह्यदं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि जय शुद्ध आचमनं समर्पयामि दुर्गादक्षिणां ओं श्रीमात्रे नमः वस्त्रे युग्मार्थं पुष्पान् समर्पयामि ओं श्रीमात्रे नमः यज्ञोपवीतार्थं परङ्कर्णार्थं पुष्पान् समर्पयामि ओं श्रीमात्रे नानाविधपरिमलपत्रं पूजां करिष्ये ओं प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः सरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सुदये नमः स्वाहाय नमः स्वधाय नमः सुधाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्म्यै नमः नित्यपुष्टाय नमः विभावर्त्यै नमः आदित्यै नमः दित्यै नमः दीप्त्याय नमः वसुधाय नमः वसुधारण्याय नमः कमलाय नमः कान्ताय नमः कामनात्यै नमः गौरसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनगाय नमः सोगाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः दुष्टाय नमः दारिद्र्यनाशिन्याय नमः प्रतिपुष्करण्याय नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः श्रिये नमः भास्कर्ये नमः बिल्वाल्याय नमः वरारोहाय नमः कन्यामसुन्दराय मुराराङ्गाय नमः हरिण्ये नमः हेममालिन्ये नमः ददातिरत्यं सिद्धेन शरणसाम्याय नमः ऋभवे नमः गदानन्द्याय वरदक्षामसप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रसंयान्द्रिया मङ्गलादेव्यै नमः विष्णुवाक्यस्थलस्थिताय नमः नारायणसमाश्रिताय नमः दारिद्र्यसञ्चन्याय नमः सर्वोपद्रववारण्याय नमः दुर्गाय नमः काल्याय नमः ब्रह्मा विष्णुदेवात्मिकाय त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्यै नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः त्रिधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्टाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः दुर्गाय नमः पुरुषोत्तमाय नमः मदोक्षिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः श्रीमात्रे नमः नानाविध परिमलपत्र पुष्पपूजान्त कुङ्कुमार्चनं समर्पयामि ओम मास्पत्तिर्वसेल्वे नानागन्धर्वं मार्गेन्द्र देवानां द्रवयमं भोगमाग्रामयामि साक्षात् देवं दर्शयामि नैवेद्यम् ओम भूर्भुवस्वाहा नैवेद्यम् ओम भूर्भुवस्वाहा दशकदेयं भर्गवती नैवेद्यमः प्रजदत्तन्मनाय सकलं सज्ञाने सकलगवनः मध्यमध्ये पानेन मस्तप्रक्षाल्यामि पादप्रक्षाल्यामि तत्र आत्मनिर्पयामि श्रीमात्रे नमः ताम्बूलार्थम् अक्षतमर्पयामि श्रीमात्रे नमः कर्पूरनीराजनम् ओम सम्राजं देवादित्यादिनो ग्रहे रश्मि राक्षसं तेजयामास गंगावति तददेवसमुद्रमंगलानि भवन्तु नित्यमंगलानि भवन्तु देवात्रं नीराजनस्य नीराजनान्तरं शुद्ध आचमनीयं समर्पयामि
ओमदमन्द्रवस्वं राजाधिराजाय प्रथयदाहिने नमो वयं वै श्रवणाय क्रमहे स्वयं कामाय मशं कामेश्वरो वै श्रवणोर्दातु भगवेराय वै श्रवणाय महाराजाय नमः महान्तत्वायं तात्मा ओनसत्यं मोनधर्मोदतं तस्सर्वभूतेषु गुहाय विश्वमतिशतं यज्ञास्मं महत्कारसं दस्वं दत्तस्वं विष्णुत्वं ब्रह्मत्वं ब्रह्म तदाभावज्योतिरं ब्रह्मावरुषं भीमातिर्म मन्त्रवचनर्पयामि प्रदक्षिणमस्कार शास्त्रनमस्कार पूर्णनर्पयामि ध्रीमात्रं मन्त्रेण क्रियाहीनं मत्तेन परमेश्वरे यत्पूजितं मया देव परिपूर्णं तस्मन्याद्यावाहनाय षोडशोपचारपूजां च कुङ्कुमार्चनं समर्पयामि।